तस्यामृतं दिवि त्रिपादोर्बहुधैर्पुरुषः पादोस्तेहा भवात् पुनः ततो विश्वं व्यक्रामत् दशने अभि तस्मात् विराट जायत विराजो अधिपूरुषः स जातो अत्यरिच्यत वज्रो निमतो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्तो अस्यासीराज्यं ग्रीष्मैर्भः शरद्भिः सप्तास्यासन् परिधयः त्रिसप्तसमितः कृताः देवा यज्ञं तन्वानाः तन्पुरुषं पशुं तयज्ञं बर्हिषि प्रोक्षन् पुरुषं जातमग्रतः तेन देवा अयजन्त साध्या ऋषयश्च ये तस्मात् सर्वभूतः संवृतं पृषदाज्यं वशोगस्तागश्चक्रे वायव्यान् आरण्यान् ग्राम्याश्च ये तस्मात् सर्वभूतः ऋतः सामानि जज्ञिरे सन्तागुंसि जज्ञिरे तस्मात् यदुस्तस्मादजायत तस्मादश्वा अजायन्त ये केचोपयातः गावो हजज्ञिरे तस्मात् जाता अजावयः यत्पुरुषं यददुः अभिगाम्यकल्पयन् मुखं भीमस्य कौ बाहु काबूरूपादा उच्येते ब्राह्मणोऽस्य मुखमासीत् बाहुरारण्यकृतः ऊरुतरस्य यद्वैश्यः प्रज्ञानं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रश्चाग्निश्च प्राणाद्वायुरजायत नाभ्या आसीदन्तरिक्षं श्रीविष्णोऽव्यौ संवर्तत वज्ञां भूमिर्दिशश्रोत्रात् तदा लोकागुम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु काले सर्वाणि रूपाणि विचित्य धीरः नामानि कल्पाभिवदयदास्ते तादा पुरस्ताद्यमुदाः चक्रप्रविद्वान् प्रतिशश्चतस्रः तमेवं विद्वान् अमृतैव भवति नान्यः पन्था अयनाय विद्यते यज्ञेन यज्ञमयजन्त देवाः तानि कर्माणि प्रथमान्यासन् तेन नागं महिमानः सचन्ते यत्र पूर्वे साध्या सन्ति देवाः सम्भूतपृथिव्यैरसाः च विश्वकर्मणः समवर्तदाहि तस्य द्रष्टाभिरतरूपमेति तत्पुरुषस्य विश्वमाचानमग्ने विवेगाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विश्वानमृतैः भवति नान्यः पन्था विद्यते यनाय प्रजापतिश्चरति गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीराः परिजानन्ति योनिं मरीचीनां पदमिच्छन्ति वेदसः यो देवेभ्यः आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मन् जनयन्तः देवा अग्रे तदब्रुवन् यस्त्वैवं ब्राह्मणो विद्यात् तस्य देवा असन्वशे
श्रीश्च ते लक्ष्मीश्च पत्न्यौ अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्यात्तम् इष्टं मनिषाना अमुं मनिषाना सर्वं मनिषाना गच्छयोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवीः स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगातु भेषजं शन्नो अस्तु द्विपदे चतुष्पदे ॐ शान्ति शान्ति शान्तिः ॐ सहना भवतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावतीतमस्तु मा विद्विषावहै ॐ शान्ति शान्ति शान्तिः कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतेः स्वभावात् करोमि यद्यत् सकलं परस्मै श्रीमन्नारायणाय समर्पयामि यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव नारायण नमोऽस्तुते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि च अतिरिक्तानि क्षमस्व पुरुषोत्तमा हरिः ओम्.